आय च नमः शूराय च मवेदिने च नमो बिल्मिने च कवचिने च नमो कर्मिणे च परुदिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो विष्णवे च प्रमेशाय च नमो निखङ्गिने चेकुदिमते च नमः तीक्ष्णे कवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः दुर्गाय च पुण्याय च नमः काट्याय च नीप्याय च नमः कुल्याय च सर्ग्याय च नमो नादेयाय च पैसन्ताय च नमः कुप्याय च पट्याय च नमो वीर्याय च विद्याय च नमो वेद्याय च विद्याय च नमो वद्याय च पद्याय च नमो वास्याय च रेभ्याय च नमो वासव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शृङ्गवे च पशुपतये च नमो उग्राय च भीमाय च नमो ग्रेवधाय च दूरे वधाय च नमो हन्त्रे च हरीरसे च नमो विषेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवाय च मयो भवाय च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवतराय च नमः पार्जाय च पार्जाय च नमः प्रतरणाय चोत्तरणाय च नमः तीर्थ्याय च कुल्याय च नमः सत्याय च फेन्याय च नमः विगत्याय च प्रवाज्याय च नमः कीर्तनशीलाय च क्षयणाय च नमः कपटिने च पुरस्तये च नमः हिरण्याय च प्रपद्याय च नमो प्रज्याय च गोष्ठ्याय च नमः सर्व्याय च गेह्याय च नमो निवेद्याय च निवेद्याय च नमः काट्याय च कमलेशाय च नमः दुर्गाय च हरिद्याय च नमः आत्मसंख्याय च हरिद्याय च नमो लोक्याय चोल्याय च नमः सूर्याय च सूर्याय च नमः पर्णाय च पर्णसदाय च नमः उद्गुरमाणाय च विनते च नमः आखिदते च प्रखिदते च नमः